परिवस्य श्री वाराही आवरणार्चनकल्पम् ताम्बूल समर्पणम् श्लोपूगी फलैस्य कर्पूरैर्नागवल्ली दलैर्युतम् मुक्ता चूर्णेन संयुक्तं ताम्बूलं प्रतिगृह्यताम् मम ॐ ताम्म आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहं ॐ ऐं ह्रीं श्रीमिङ्गलानीं दक्षिण्यै श्रीवाराह्यम्बायै ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं मुखे शुद्ध आचमनं समर्पयामि। नीराजन समर्पणम् श्लूघृतवर्ति सहसैश्च कर्पूर शकलैस्तथा नीराजनं गृहाणेदं प्रीत्यर्थं प्रतिगृह्यतां मम ॐ यः शुचिः प्रयतो भूत्वा जुहुयादाचमन्वहम् श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत् ॐ ऐं ह्रीं श्रीमिङ्गलाम्बं दज्जिन्यै श्रीवाराह्यम्बायै आनन्दकर्पूरमङ्गलदिव्य नीराजनं सन्दर्शयामि नीराजनानन्तरं मुखे शुद्ध आचमनं समर्पयामि। वस्त्रपुष्पसमर्पणम् मम ॐ आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुताः ऋषयस्ते त्रयः पुत्रा स्वयं श्री देवी देवता मम वराहमुख्यै विद्महे दण्डनाथाय धीमहि तन्नो ऋग्नि प्रचोदयात् ॐ ऐं ह्रीं श्रीमिङ्गलान्नं श्रीवाराह्यम्बायै दिव्यसुवर्णमण्डपुष्पाक्षतान् समर्पयामि। मम ॐ आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुताः ऋषयस्ते त्रयः पुत्रा स्वयं श्री देवी देवता मम वराहमुख्यै विद्महे दण्डनाथाय धीमहि तन्नो ऋग्नि प्रचोदयात् ॐ ऐं ह्रीं श्रीमिङ्गलान्नं श्रीवाराह्यम्बायै दिव्यसुवर्णमण्डपुष्पाक्षतान् समर्पयामि। समर्पणम् मम ॐ आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुताः ऋषयस्ते त्रयः पुत्रा स्वयं श्री देवी देवता मम वराहमुख्यै विद्महे दण्डनाथाय धीमहि तन्नो ऋग्नि प्रचोदयात् ॐ ऐं ह्रीं श्रीमिङ्गलान्नं श्रीवाराह्यम्बायै दिव्यसुवर्णमण्डपुष्पाक्षतान् समर्पयामि। समर्पणम् मम ॐ आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुताः ऋषयस्ते त्रयः पुत्रा स्वयं श्री देवी देवता मम वराहमुख्यै विद्महे दण्डनाथाय धीमहि तन्नो ऋग्नि प्रचोदयात् ॐ ऐं ह्रीं श्रीमिङ्गलान्नं श्रीवाराह्यम्बायै दिव्यसुवर्णमण्डपुष्पाक्षतान् समर्पयामि। समर्पणम् मम ॐ आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुताः ऋषयस्ते त्रयः पुत्रा स्वयं श्री देवी देवता मम वराहमुख्यै विद्महे दण्डनाथाय धीमहि तन्नो ऋग्नि प्रचोदयात् ॐ ऐं ह्रीं श्रीमिङ्गलान्नं श्रीवाराह्यम्बायै दिव्यसुवर्णमण्डपुष्पाक्षतान् समर्पयामि। समर्पणम् मम ॐ आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुताः ऋषयस्ते त्रयः पुत्रा स्वयं श्री देवी देवता मम वराहमुख्यै विद्महे दण्डनाथाय धीमहि तन्नो ऋग्नि प्रचोदयात् ॐ ऐं ह्रीं श्रीमिङ्गलान्नं श्रीवाराह्यम्बायै दिव्यसुवर्णमण्डपुष्पाक्षतान् समर्पयामि।